श्री नवग्रह पीडा हरिस्तोत्रम। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषम स्थान संभूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषम स्थान संभूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्य सम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचोर्धकेश्च पीडां हरतु मे शिखिः। अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषम स्थान संभूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषम स्थान संभूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्य सम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचोर्धकेश्च पीडां हरतु मे शिखिः। अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषम स्थान संभूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषम स्थान संभूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्य सम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचोर्धकेश्च पीडां हरतु मे शिखिः। अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषम स्थान संभूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषम स्थान संभूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां
चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्ष्यः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्रिः गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्ष्यः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचोर्धकेश्च पीडां हरतु मे शिखिः अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्ष्यः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्रिः गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्ष्यः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचोर्धकेश्च पीडां हरतु मे शिखिः अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्ष्यः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्रिः गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्ष्यः शिवप्रियः मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचोर्धकेश्च पीडां हरतु मे शिखिः अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीडां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीडां हरतु मे कुजः उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः देवमन्त्री विशालाक्ष्यः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः दैत्यमन्त्रिः गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीडां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्ष्यः शिवप्रियः मन्दचारः प्रसन्नात्मा
पीड़ां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचूर्धकेश्च पीड़ां हरतु मे सिकिः अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीड़ां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीड़ां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीड़ां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीड़ां हरतु मे कुजः उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीड़ां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीड़ां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीड़ां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मंदचारः प्रसन्नात्मा पीड़ां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचूर्धकेश्च पीड़ां हरतु मे सिकिः अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीड़ां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीड़ां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीड़ां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीड़ां हरतु मे कुजः उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीड़ां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीड़ां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीड़ां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मंदचारः प्रसन्नात्मा पीड़ां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचूर्धकेश्च पीड़ां हरतु मे सिकिः अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीड़ां हरतु मे तमः ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीड़ां हरतु मे रविः रोहिणीशः सुधामूर्तिः सुधागात्रः सुदासनः विषमस्थानसम्भूतां पीड़ां हरतु मे विदुः भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृतविष्टिहर्ता च पीड़ां हरतु मे कुजः उत्पातरूपो जगतां चंद्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीड़ां हरतु मे बुधः देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीड़ां हरतु मे गुरुः दैत्यमन्त्री गुरुस्तेषां प्राणदस्य महामतिः प्रभुस्तताराग्रहाणां च पीड़ां हरतु मे भृगुः सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः मंदचारः प्रसन्नात्मा पीड़ां हरतु मे शनिः महाशीरा महावक्त्रो दीर्घदृष्टो महाबलः अतनुचूर्धकेश्च पीड़ां हरतु मे सिकिः अनेकरूपवर्णेश्च शतसो अथ सहस्रशः उत्पातरूपो जगतां पीड़ां हरतु मे तमः इति श्री नवग्रह स्तोत्राणि संपूर्णम्।